त्वमेव केवलं महत्त्वासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं प्रकृतमस्मि सत्यमस्मि अवत्वं माम् अवकारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूजानमवशिष्यम् अवपश्चात्तार अवपुरस्तार अवोत्तरात्तार अवदक्षिणात्तार अवचोर्ध्वात्तार अवाधरात्तार सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो